सर्वेभ्यः स्वागतम्। अथ 22तमं पद्यं द्रक्ष्यामः। वत्सोत्सुकापि स्तिमिता सपर्यां प्रत्यग्रहीत्सेति ननन्दतुस्तौ भक्त्योपपन्नेषु हि तद्विधानां प्रसादचिह्नानि पुरः फलानि। पदच्छेदः। वत्सोत्सुका अपि स्तिमिता सपर्यां प्रत्यग्रहीत् सा इति ननन्दतुः तौ भक्त्या उपपन्नेषु हि तद्विधानां प्रसादचिह्नानि पुरः फलानि। अधुना कविः ब्रवीति तौ ननन्दतुः, तौ दंपती सुदक्षिणा दिलीपौ ननन्दतुः आनन्दितौ सन्तुष्टौ अभवताम्। ननन्द ननन्दतुः ननन्दुः टुनदि समृद्धौ इति धातुः। तत्रापि आनन्दः नाम आसमन्तात् समृद्धिः। एवञ्च समृद्धिजन्यः यद्वा समृद्धि एवं समृद्धिजन्यः यः सन्तोषः भवति, समृद्ध्यनुभवरूपः यः सन्तोषः सः आनन्दः इति वक्तुं शक्यः। एवञ्च तथा तौ ननन्दतुः। किमर्थं तौ ननन्दतुः? सा वत्सोत्सुका अपि स्तिमिता सती सपर्यां प्रत्यग्रहीत् इति। अनेन हेतुना, केन हेतुना? सा धेनुः वत्सोत्सुका अपि। इदानीम् अत्र प्रकरणं किं? सा धेनुः इदानीं वनात् प्रत्यागता, एवं खलु? वनात् सा धेनुः प्रत्यागता। तदा तावत् सा पूर्वं तावत् दृष्टवती तां धेनुं। तदनन्तरम् अत्र प्रदक्षिणीकृत्य नमस्कृत्य च सा आनर्चा इति उक्तम्। इदानीं तस्याः हृदि, तस्याः धेन्वाः हृदि कः भावः भवति? मम वत्सः द्रष्टव्यः, मम वत्सः द्रष्टव्यः इति वत्सविषये उत्कण्ठिता भवति सा धेनुः। मम वत्सः द्रष्टव्यः, सः लालनीयः, दुग्धं सः पायनीयः इति इदं भवति खलु। स्वविषये, स्वपत्नी वा स्वपुत्रः वा स्वमाता, एवञ्च तद्विषये उत्कटेच्छा अधिका भवति खलु जन्तूनाम्। एवञ्च इदानीं जन्तूनां नाम सर्वेषां, मनुष्यो वा अन्ये प्राणिनः वा भवन्तु। एवञ्च वत्सविषये उत्सुकता। इदानीं प्रातः प्रभृति सायान्तं वत्सः न दृष्टः इति कृत्वा तद्विषये उत्सुकता सहजा भवति। तथा उत्कण्ठिता अपि सा स्तिमिता सती। स्तिमिता नाम अचञ्चला, निश्चला इत्यर्थः। निश्चला सती सपर्यां पूजां प्रत्यग्रहीत्, स्वीकृतवती। शीघ्रं शीघ्रं पूजा समाप्यतां, मया मम वत्सः द्रष्टव्यः इति भावः नासीत्। या कापि पूजा, या कापि सेवा, सपर्या नाम सेवा, पूजा, एवञ्च या कापि सेवा अत्र विहिता सुदक्षिणया, सा सर्वा अपि सेवा अत्यन्तं स्तिमिततया, अत्यन्तम् अचञ्चलतया, निश्चलतया सा गृहीतवती इति कृत्वा तौ दंपती ननन्दतुः। इदानीम् अत्र जिज्ञासा उत्पद्येत यत् भवतु, इदानीं स्तिमिता सती सा प्रत्यग्रहीत् इति कश्चन विशेषः एव। तन्नाम विशेषः नाम कश्चन आनन्दस्थानम् एव, आनन्दविषयः एव। तथापि तत्र आनन्दे इतोपि अन्यः कः अस्ति विशेषः इति जिज्ञासायाम् उक्तस्य समर्थनार्थम् उत्तरार्धं ब्रवीति। भक्त्योपपन्नेषु हि तद्विधानां प्रसादचिह्नानि पुरः फलानि। तद्विधानां प्रसादचिह्नानि, तस्याः विधा इव विधा येषां ते तद्विधाः, तत्प्रकारकाः इत्यर्थः। एवञ्च तद्विधानां, तन्नाम धेनुसदृशा, इदानीं नन्दिनी सदृशानां महतां, तन्नाम तद्विधाः नाम अत्र सा तस्याः विधा इव विधा येषां ते इत्युक्तं चेत् तस्याः प्रकारः कः? महत्त्वं। तन्महत्त्वं येषु वर्तते ते महान्तः। एवञ्च तथा भूतानां महतां, तद्विधानां नाम तथा भूतानां महतां, तन्नाम महत्यः याः व्यक्तयः, यद्वा महत्त्ववन्ति यानि तत्त्वानि अथवा याः व्यक्तयः,
तथा भूतानां महतां प्रसादचिह्नानि प्रसादः नाम प्रसन्नता चिह्नं लक्षणम् एवञ्च प्रसन्नतायाः लक्षणानि किं किं सूचयन्ति तानि पुरःफलानि पुरः नाम पुरोगतं फलम् अत्यन्तम् आसन्नं फलं येषां तानि पुरःफलानि प्रसादचिह्नानि अविलम्बितफलानि तन्नाम महान्तः प्रसन्नाश्चेत् तत्फलमपि अचिरादेव अनुभूयते तत्र तत्फलस्य फलस्य अनुभवे विलम्बः न भविष्यति यदि कश्चित् महान् प्रसन्नः समभूत् तर्हि अस्माकं तस्मात् यत्किञ्चित् फलं प्राप्तव्यं वर्तते तत् इदानीं प्राप्तमित्येव अतः पुरःफलं नाम पुरः किम् अक्ष्णोः सम्मुखे एव तदीयं फलम् अस्ति इति अभिप्रायः अस्तीव अभिप्रायः एवञ्च पुरःफलानि नाम अविलम्बितफलानि पुरोवर्तीनि फलानि येषां पुरोवर्तिफलं येषां तानि पुरःफलानि इत्यर्थः एवञ्च केषां भक्त्योपपन्नेषु भक्त्या उपपन्नेषु भक्त्या उपपन्नाः ये जनाः भवन्ति तेषु विषये तद्विषये इदम् उक्तं वर्तते एवञ्च ये तावत् भक्त्या उपपन्नाः तेषु तद्विधानां प्रसन्नतायाः लक्षणानि पुरःफलानि इति कविः सुन्दरं तत्र पूर्वार्धे उक्तम् अर्थम् उत्तरार्धेन सुन्दरं समर्थयति एवञ्च नन्दिनी स्तिमिता प्रत्यग्रहीत इति तयोः आनन्दस्य हेतुः कः नन्दिनी प्रसन्ना वर्तते इति आनन्दस्य हेतुः इदा नन्दिन्याः प्रसादः कथम् आनन्दहेतुर्भवितुमर्हति इति यः विशेषः वर्तते तस्य विशेषस्य समर्थनार्थं सामान्यं किञ्चित् कथितं किं महतां प्रसादः सर्वदापि अविलम्बितं फलं प्रददाति तस्मात् हेतोः महतां प्रसादः आनन्दहेतुर्भवति इति पूर्वार्धे उक्तस्य विशेषस्य उत्तरार्धे उक्तेन सामान्येन समर्थनं कृतमिति कृत्वा अर्थान्तरन्यासः अलङ्कारः अत्र द्रष्टुं शक्यः इदानीं पुनः अन्वयानुसारम् अर्थं ब्रवीमि सा धेनुः वत्सोत्सुका अपि वत्से उत्कण्ठिता अपि स्तिमिता निश्चला सती सपर्यां प्रत्यग्रहीत सेवां प्रत्यग्रहीत स्वीकृतवती इति नाम इत्यनेन हेतुना तौ सुदक्षिणादिलीपौ ननन्दतुः सन्तुष्टौ आनन्दितौ हि इति क्वचित् काव्येषु व्याख्यानेषु हि यतः इति ददति अत्र भक्त्योपपन्नेषु हि इत्यस्ति खलु एतन्मया अत्र न उल्लिखितम् अत्र भवन्तः हि यतः इति योजयितुं शक्ष्यन्ति यस्मात् भक्त्या उपपन्नेषु परमप्रेम्णा युक्तेषु भक्तिः नारदेन सा त्वस्मिन् परमप्रेमस्वरूपा इति लक्षणं नारदेन कथितं वर्तते अतः परमप्रेम निष्कल्मषं यद्वा अहेतुकं प्रेम परमप्रेम इति कथ्यते एवञ्च भक्त्या परमप्रेम्णा उपपन्ने युक्तेषु तद्विधानां धेनुसदृश नन्दिनीसदृशानां महतां प्रसादचिह्नानि प्रसन्नतायाः लक्षणानि पुरःफलानि अविलम्बितफलानि यद्वा पुरोवर्तिफलानि इत्यर्थः मल्लिनाथस्तावत् भक्तिशब्दस्य पूज्येष्वनुरागो भक्तिः इति विवरणं प्रादात् पूज्येषु अनुरागः एवञ्च भक्तिः नाम प्रीतिरेव अनुरागः एव अधिकेषु पूज्येषु या प्रीतिः सा भक्तिः इति इदानीं विग्रहवाक्यं वत्सोत्सुका वत्से उत्सुका वत्सोत्सुका सप्तमी तत्पुरुषः समासः अत्र किम् अधिकरणं वैषयिकम् तत्र अधिकरणं त्रिविधं कथ्यते औपश्लेषिकं
अभिव्यापकं वैषयिकं चेति तद्विषये रामायणे मम आसक्तिर्वर्तते इति यदा उच्यते रामायणविषये आसक्तिः एवञ्च अधिकरणं विषयरूपं तस्मात् अत्रापि वत्से उत्सुका वत्सविषये उत्कण्ठिता इति विषयरूपम् अधिकरणं वैषयिकम् अधिकरणम् इत्युच्यते इदम् उत्सुकत्वं नाम उत्कण्ठा उत्सुकत्वम् एवञ्च वत्से उत्सुका वत्सोत्सुका सप्तमी तत्पुरुष समासः अपीत्यव्ययं स्तिमिता आकारान्त स्त्रीलिङ्गः स्तिमिता शब्दः यद्यपि स्तिम इति धातोः तप्रत्यय इदं रूपं भवति तन्नावश्यकं सपर्यां सपर्या सेवा इत्यर्थः प्रत्यग्रहीत् ग्रह उपादाने इति धातुः गृह्णाति इति भवति लट्लकारे गृह्णाति गृह्णीतः गृह्णन्ति तस्य लुङ्लकारे अग्रहीत् इति रूपं भवति प्रतिगृह्णाति प्रतिगृह्णाति आदत्ते स्वीकरोति इत्यर्थः प्रतिग्रहः तत्रापि दानं प्रतिग्रहः इति दानरूपेण यद्दीयते तस्य स्वीकरणं प्रतिग्रहः इत्युच्यते एवञ्च पूजा दानं सेवा तस्याः प्रतिग्रहः इति कथ्यते एवञ्च प्रतिगृह्णाति तस्य लुङ्लकारे प्रत्यग्रहीत् इति रूपं भवति सा इति ननन्दतुः टुनदि समृद्धौ इति धातुः परस्मैपदी लट्लकारे नन्दति नन्दतः नन्दन्ति इति रूपाणि लिट्लकारे ननन्द ननन्दतुः ननन्दुः इत्येवं रूपाणि भवन्ति तत्र लिट्लकारे प्रथमपुरुषे द्विवचने ननन्दतुः इति रूपं तौ इति प्रसिद्धमेव भक्त्या भज सेवायाम् इति धातोः क्तिन् प्रत्यये भक्तिः इति रूपं भवति इदम् इकारान्तः अयं स्त्रीलिङ्गः शब्दः भक्तिः अन्यः कश्चित् भक्तिशब्दः वर्तते यः विभागः इत्यर्थं सूचयति यथा प्रथमा विभक्तिः द्वितीया विभक्तिः तत्र विभक्तिः विभागः इत्यर्थः तस्मिन् अर्थे भक्तिरिति शब्दोऽपि प्रयुज्यते केवल भक्तिशब्दोऽपि विभाग इत्यर्थे प्रयुज्यते भवतु नाम अत्र तावत् भक्तिः नाम भक्तिः पूज्येष्वनुरागः भक्तिः इति मल्लिनाथो व्याख्याति सा त्वस्मिन् परमप्रेमस्वरूपा इति तु नारदभक्तिसूत्रे अन्यत्रापि भक्तिशब्दस्य व्याख्यानं विभिन्नं वर्तते भवतु नाम एवञ्च इकारान्तः स्त्रीलिङ्गः क्तिन् प्रत्ययविधायकं सूत्रं स्त्रियाङ् क्तिन् इति गतिः मतिः कृतिः प्रीतिः तुष्टिः हृष्टिः एवं पुष्टिः एवं रूपाणि भवन्ति क्तिन् प्रत्ययान्तः शब्दः स्त्रीलिङ्गे एव भवति भक्त्या उपपन्नेषु उपसर्गपूर्वक पदगतौ इति धातुः उपपद्यते पदगतौ इति धातुः लट्लकारे उपपद्यते इति रूपं भवति उपपत्तिः नाम युक्तिः योगः अथवा प्राप्तिः उपपद्यते युक्तः भवति अथवा प्राप्यते प्राप्नोति इत्यर्थाः भवन्ति क्तप्रत्यये सति उपपद् ता तत्र रदाभ्यां निष्ठातोनः पूर्वस्य च दः इति सूत्रं वर्तते प्रागपि मया तत् सूत्रं व्याख्यातं रदाभ्यां परस्य निष्ठातस्य नकारादेशः स्यात् रेफदकाराभ्यां परस्य क्तक्तवतु प्रत्ययोः तकारस्य नकारादेशः भवति उपपद् पूर्वस्य च दः पूर्वस्य दकारस्यापि नकारादेशः भवति रेफशकाराभ्यां परस्य निष्ठातकारस्य नकारादेशः भवति निष्ठा नाम तक्तवतु निष्ठा तक्तवतु प्रत्ययोः उभयोरपि निष्ठा इति संज्ञा एवञ्च क्तप्रत्ययस्य तकारः दकारात् परः अस्ति इति कृत्वा तस्य नकारादेशः पूर्वस्य च दः पूर्वस्य दकारस्यापि नकारादेशः भवति एवञ्च उपपद्ता इति यदस्ति तत् उपपन्न इति भवति उपपन्नः सप्तमी बहुवचने उपपन्नेषु इति रूपं हि इति अव्ययं तद्विधानां तस्याः विधा इव विधा येषां ते तद्विधाः विधा शब्दः आकारान्त स्त्रीलिङ्गः प्रकारार्थकः विधा प्रकारः इदानीं विविधः इत्युच्यते खलु बहुप्रकारः इत्यर्थः बहुविधः बहवः विधाः यस्य सः बहुविधः बहुप्रकारकः इत्यर्थः भवति अस्तु तद्विधाः तेषां तद्विधानां षष्ठी बहुवचने रूपं
प्रसादचिह्नानि प्रसादस्य चिह्नानि प्रसादचिह्नानि प्रथमा बहुवचने एव अस्ति रूपम् पुरः फलानि पुरः फलं येषां पुरः इत्यस्य पुरोगतं पुरस्थितम् इत्यर्थः भवति एवञ्च पुरः फलं येषां यद्वा पुरोगतानि फलानि येषाम् इति कर्तुं युक्तम् पुरोगतानि फलानि येषां गतशब्दस्य लोपः भवति अनन्तरं पुरोगतानि फलानि येषां तानि पुरः फलानि इति रूपं भवति एतावता पद्यं व्याख्यातं यदि कापि जिज्ञासा वर्तते तर्हि कक्षायां चर्चितुं शक्यते